अथ श्रीसुब्रह्मण्यत्रिशक्तिस्तोत्रम्। श्रीं सौं शरवणभवः शरचन्द्रायुतप्रभः शशाङ्कशेखरसुतः शचीमाङ्गल्यरक्षकः शतायुष्यप्रदाता च शतकोटिरविप्रभः शचीवल्लभसुप्रीतः शचीनायकपूजितः शचीनाथ चतुर्वक्त्र देवदैत्याभिवन्दितः शचीशार्तिहरश्चैव शम्भुः शम्भूपदेशकः शङ्कर शङ्करप्रीतः शम्याककुसुमप्रियः शङ्कुकर्णमहाकर्ण प्रमुखाद्यभिवन्दितः शचीनाथ सुताप्राणनायकः शक्तिपाणिमान् शङ्खपाणिप्रियः शङ्कोपमशङ्गलसुप्रभः शङ्खघोषप्रियः शङ्खचक्रशूलादिकायुधः शङ्खधाराभिषेकादिप्रियः शङ्करवल्लभः शब्दब्रह्ममयश्चैव शब्दमूलान्तरात्मकः शब्दप्रियः शब्दरूपः शब्दानन्दः शचीस्तुतः शतकोटिप्रविस्तारयोजनायतमन्दिरः शतकोटिरविप्रख्य रत्नसिंहासनान्वितः शतकोटिमहर्षीन्द्रसेवितो भयपार्श्वभूः शतकोटिसुरस्त्रीणां नृत्तसङ्गीतकौतुकः शतकोटीन्द्रदिक्पालहस्तचामरसेवितः शतकोट्याखिलाण्डादि महाब्रह्माण्डनायकः शङ्खपाणिविधिभ्याञ्च पार्श्वयोरुपसेवितः शङ्खपद्मनिधीनाञ्च कोटिभिः परिसेवितः शशाङ्कादित्यकोटिभिः सव्यदक्षिणसेवितः शङ्खपालाद्यष्टनागकोटिभिः परिसेवितः शशाङ्कारपतङ्गादिग्रहनक्षत्रसेवितः शशिभास्करभौमादिग्रहदोषार्तिभञ्जनः शतपत्रद्वयकरः शतपत्रार्चनप्रियः शतपत्रसमासीनः शतपत्रासनस्तुतः शारीरब्रह्ममूलादि षडाधारनिवासकः शतपत्रसमुत्पन्न ब्रह्मगर्भविभेदनः शशाङ्कार्धजटाजूटः शरणागतवत्सलः रकाररूपो रमणो राजीवाक्षोरहोगतः रतीशकोटिसौन्दर्यो रविकोट्युदयप्रभः रागस्वरूपो रागघ्नो रक्ताब्जप्रिय एव च राजराजेश्वरी पुत्रो राजेन्द्रविभवप्रदः रत्नप्रभाकिरीटाग्रो रविचन्द्राग्निलोचनः रत्नाङ्गदमहाबाहु रत्नताटङ्कभूषणः रत्नकेयूरभूषाढ्यो रत्नहारविराजितः रत्नकिङ्किणिकाञ्च्यादिबद्धसत्कटिशोभितः रवसंयुक्तरत्नाभनूपुराङ्घ्रिसरोरुहः रत्नकङ्कणचूल्यादि सर्वाभरणभूषितः रत्नसिंहासनासीनो रत्नशोभितमन्दिरः राकेन्दुमुखषट्कश्च रमावाण्यादिपूजितः राक्षसामरगन्धर्व कोटिकोट्याभिवन्दितः रणरङ्गे महादैत्यसङ्ग्राम जयकौतुकः राक्षसानीकसंहारकोपाविष्टायुधान्वितः
राक्षसाङ्गसमुत्पन्न रक्तपानप्रियायुधः रवयुक्तधनुर्हस्तो रत्नकुक्कुटधारणः रणरङ्गजयो रामस्तोत्रश्रवणकौतुकः रम्भाघृताची विश्वाची मेनकाद्यभिवन्दितः रक्तपीताम्बरधरो रक्तगन्धानुलेपनः रक्ताद्वादशपद्माक्षो रक्तमाल्यविभूषितः रविप्रियो रावणेशस्तोत्रसाममनोहरः राज्यप्रदो रन्ध्रगुह्यो रतिवल्लभसुप्रियः रणानो बन्धनिर्मुक्तो राक्षसानीकनाशकः राजीवसम्भवद्वेषी राजीवासनपूजितः रमणीयमहाचित्रमयूरारूढसुन्दरः रमानाथास्तुतो रामो रकाराकर्षणक्रियः वकाररूपो वरदो वज्रशक्त्यभयान्वितः वामदेवादिसम्पूज्यो वज्रपाणिमनोहरः वाणीस्तुतो वासवेशो वल्लीकल्याणसुन्दरः वल्लीवदनपद्मार्को वल्लीनेत्रोत्पलोडुपः वल्लीद्विनयनानन्दो वल्लीचित्ततटामृतं वल्लीकल्पलतावृक्षो वल्लीप्रियमनोहरः वल्लीकुमुदहास्येन्दुः वल्लीभाषितसुप्रियः वल्लीमनोहृत्सौन्दर्यो वल्लीविद्युल्लताघनः वल्लीमङ्गलवेषाढ्यो वल्लीमुखवशङ्करः वल्लीकुचगिरिद्वन्द्व कुङ्कुमाङ्कितवक्षकः वल्लीशो वल्लभो वायो सारथिर्वरुणस्तुतः वक्रतुण्डानुजो वत्सो वत्सलो वत्सरक्षकः वत्सप्रियो वत्सनाथो वत्सवीरगणावृतः वारणाननदैत्यग्नो वातापीघ्नोपदेशकः वर्णगात्रमयूरस्थो वर्णरूपो वरप्रभुः वर्णस्थो वारणारूढो वज्रशक्त्यायुधप्रियः वामाङ्गो वामनयनो वचद्भूर्वामनप्रियः वरवेषधरो वामो वाचस्पतिसमर्चितः वसिष्ठादिमुनिश्रेष्ठ वन्दितो वन्दनप्रियः वकार नृपदेवस्त्री चोरभूतारिमोहनः नकाररूपो नादान्तो नारदादिमुनिस्तुतः नकारपीठमध्यस्थो नगभेदी नगेश्वरः नकारनादसन्तुष्टो नागाशनरथस्थितः नकारजपसुप्रीतो नानावेशो नगप्रियः नकारबिन्दुनिलयो नवग्रहस्वरूपकः नकारपठनानन्दो नन्दिकेश्वरवन्दितः नकारघण्टानिनदो नारायणमनोहरः नकारनादश्रवणो नलिनोद्भवशिक्षकः नकारपङ्कजादित्यो नववीराधिनायकः नकारपुष्पभ्रमरो नवरत्नविभूषणः नकारानर्कशयनो नवशक्तिसमावृतः नकारवृक्षकुसुमो नाट्यसङ्गीतसुप्रियः नकारबिन्दुनादज्ञो नयज्ञो नयनोद्भवः नकारपर्वतेन्द्राग्र समुत्पन्नसुधारणिः
नकारपेटकमणेर्नागपर्वतमन्दिरः नकारकरुणानन्दो नादात्मा नागभूषणः नकारकिङ्किणीभूषो नयनादृश्यदर्शनः नकारवृषभावासो नामपारायणप्रियः नकारकमलारूढो नामानन्तसमन्वितः नकारतुरगारूढो नवरत्नादिदायकः नकारमकुटज्वालामणिर्नवनिधिप्रदः नकारमूलमन्त्रार्थो नवसिद्धादिपूजितः नकारमूलनादान्तो नकारस्तम्भनक्रियः भकाररूपो भक्तार्थो भवो भर्गो भयापहः भक्तप्रियो भक्तवन्द्यो भगवान् भक्तवत्सलः भक्तार्थी भञ्जनो भद्रो भक्तसौभाग्यदायकः भक्तमङ्गलदाता च भक्तकल्याणदर्शनः भक्तदर्शनसन्तुष्टो भक्तसङ्घसुपूजितः भक्तस्तोत्रप्रियानन्दो भक्ताभीष्टप्रदायकः भक्तसम्पूर्णफलदो भक्तसाम्राज्यभोगदः भक्तसालोक्यसामीप्य रूपमोक्षवरप्रदः भवौषधेर्भवघ्नश्च भवारण्यदवानलः भवान्धकारमार्ताण्डो भववैद्यो भवायुधं भवशैलमहावज्रो भवसागरनाविकः भवमृत्युभयध्वंसी भावनातीतविग्रहः भवभूतपिशाचघ्नो भास्वरो भारतीप्रियः भाषितध्वनिमूलान्तो भावाभावविवर्जितः भानुकोपपितृध्वंसी भारतीशोपदेशकः भार्गवीनायक श्रीमद् भागिनेयो भवोद्भवः भारक्रौञ्चासुरद्वेषो भार्गवीनाथवल्लभः भटवीरनमस्कृत्यो भटवीरसमावृतः भटतारागणोद्वीषो भटवीरगणस्तुतः भागीरथेयो भाषार्थो भावनाशबरीप्रियः भकारो कलिचोरारी भूताद्युच्चाटनोद्यतः वकारसुकलासंस्थो वरिष्ठो वसुदायकः वकारकुमुदेन्दुश्च वकाराब्धिसुधामयः वकारामृतमाधुर्यो वकारामृतदायकः दक्षे वज्राभीतियुतो वामे शक्तिवरान्वितः वकारोधति पूर्णेन्दुः वकारोधति मौक्तिकं वकारमेघसलिलो वासवात्मजरक्षकः वकारफलसारज्ञो वकारकलशामृतं वकारपङ्कजरसो वसुर्वंशविवर्धनः वकारदिव्यकमल भ्रमरो वायुवन्दितः वकारशशिसङ्काशो वज्रपाणिसुताप्रियः वकारपुष्पसद्गन्धो वकारतटपङ्कजं वकारभ्रमरध्वानो वयस्तेजो बलप्रदः वकारवनितानाथो वश्याद्यष्टप्रियाप्रदः वकारफलसत्कारो वकारराज्यहुताशनः
वर्चस्वी वाङ्मनोतीतो वाताप्यरिकृतप्रियः वकारवटमूलस्थो वकारजलधेस्तटः वकारगङ्गावेगाब्धिः वज्रमाणिक्यभूषणः वातरोगहरो वाणी गीतश्रवणकौतुकः वकारमकरारूढो वकारजलदेःपतिः वकारमलमन्त्रार्थो वकारगृहमङ्गलम् वकारस्वर्गमाहेन्द्रो वकारारण्यवारणः वकारपञ्जरशुको वलारीतनयास्तुतः वकारमन्त्रमलय सानुमन्मन्दमारुतः वाद्यन्तभान्तषट्क्रम्य जपान्ते शत्रुभञ्जनः वज्रहस्तसुतावल्ली वामदक्षिणसेवितः वकुलोत्पलकादम्ब पुष्पदामस्वलङ्कृतः वज्रशक्त्यादिसम्पन्न द्विषट्पाणी सरोरुहः वासनागन्धलिप्ताङ्गो वषट्कारो वशीकरः वासनायुक्तताम्बूल पूरिताननसुन्दरः वल्लभानाथसुप्रीतो वरपूर्णामृतो दधिः इति श्रीसुब्रह्मण्यत्रिशतिस्तोत्रम्।